कर्तुं प्रभवामः, किन्तु सामाजिकानां कृते अपि तथैव काञ्चित् आशाम् उज्जीवयिष्यामः यत् संस्कृते सर्वमस्ति, संस्कृतस्य यत् स्थलमस्ति तस्मिन् स्थले सर्वाणि शास्त्राणि पतन्ति एव। अतः अस्माभिः एकादश व्याख्यानानां 10 व्याख्यानानि एव अस्माभिः पर्यालोचितानि। अद्य तु एकादश व्याख्यानम्। अस्माकं प्रार्थना मुररिकृत्य ये अत्र समागताः सन्ति, इतः पूर्वं वयं सर्वे तेषां व्याख्यानं श्रुतवन्तः, किन्तु जगन्नाथस्य प्रसादरूपेण। अद्य तु अस्माकं सौभाग्यं तयेव विद्वांसः, किन्तु भगवतः विश्वनाथस्य प्रसादत्वेन अस्माकं पुरस्तात् उपस्थाय स्वकीयं व्याख्यानम् उपस्थापयिष्यन्ति। आदौ तु व्यासश्री ज्ञानदीप व्याख्यानमाला पक्षतः तेषां शुभाभिनन्दनम् अहं करोमि। अस्माकम् अत्यन्त प्रियतमाः विद्वांसः इमे भवन्ति। आचार्य प्रियव्रत मिश्र महोदयाः स्वज्ञानकौशलेन स्वपुरुषार्थेन एव अद्य गुरुकुल शिक्षातः अर्थात वेदव्यास गुरुकुलात् गत्वा कदाचित् काशी विश्वनाथस्य या महती परंपरा वर्तते, शास्त्रीय परंपरा, तत्रैव परंपरायां विद्वत्तरंगत्वेन इमे संयोजिता। वयं तावत् भाग्यवन्तः, वयं गौरवान्विताः, एतादृश विद्वांसः अस्माकम् उत्कलस्य वरपुत्राः भवन्ति। अपि तु तत्र रमेश चंद्र पंडा महोदयाः, गोकुल मिश्रपादाः, सरोज कुमार पाढ़ी महोदयाः अपि शास्त्रीय चर्चां कुर्वन्ति। तैः सह मिलित्वा इदानीम् उत्कलस्य प्रतिष्ठां ख्यापयितुं तत्र सन्नद्धाः सन्ति। अस्तु, अद्य तु एकस्य प्रमुख विषयस्य चर्चा भविष्यति, बहुशास्त्रीय गवेषणा। इतः पूर्वं बहुशास्त्रीय गवेषणा, अंतःशास्त्रीय गवेषणा इति विषयमुदरीकृत्य एव तत्र संभावनाः इति विषयमुदरीकृत्य अस्माभिः पर्यालोचनं कृतम्। अद्य पुनश्च तत् व्याख्यानं परिष्कर्तुं स्वतन्त्रतया एव व्याकरणशास्त्रे बहुशास्त्रीय गवेषणा कथं स्यात् तस्मिन् विषये वयं चर्चां करिष्यामः। अस्तु, महान् कालः एव व्ययीकृतः। इदानीं मनोरञ्जने अस्माकं दुर्गाशरण रथमहोदय वैदिक मंगलाचरणं करिष्यन्ति। ततः प्रमोद चंद्र मिश्रवर्याः सन्ति, तेषां साक्षात् आशीर्वादं वयं स्वीकरिष्यामः। ततः प्रशांत कुमार महोदयाः एव संयोजनं करिष्यन्ति। दुर्गाशरण रथमहोदय सम्प्रार्थ्यन्ते वैदिक मंगलम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। या ते धामानि परमाणि या वमाया मध्यमा विश्वकर्मन्नुते मा सख्या सखिभ्यो हविषस्वधावः स्वयं योजस्वतन्वं वृधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम सनो विश्वानि हवनानि जोषद्विश्वसं भूरवसे साधुकर्मा विश्वकर्मन् हविषा वावृधानः स्वयं योजस्व पृथिवीमुतद्याम् मह्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु विश्वकर्मन् हविषा वर्धनेन त्रातारमिन्द्रमकृणोरयुध्यम् तस्मै विषः समनमन्तपूर्वीरयमुग्रो विहव्यो यथा सत् यो नः पिता जनिता यो विधाता धामानि वेद भुवनानि विश्वा यो देवानान्नामधा एक एव तग्गोऽसं प्रश्नं भुवनायन्त्यन्या। हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य
सभापतयः अस्माकं समेषाम् आचार्याः गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरिकृष्ण सत्पथि महोदयाः येषाम् आशीर्वचनेन येषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति। कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः नतिततिः विनिवेदयामि अपि च तेषाम् अभिवन्दनं करोमि। पुनश्च अस्माभिः सह ये संयोजिताः सन्ति ते अपि अस्माकं समेषाम् आचार्याः गुरवः साक्षात् सरस्वती येषां कंठाग्रे विराजते कवितल्लजाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः अस्माकं गुरवः प्रमोदचन्द्र मिश्र महोदयाः ये अत्र उपस्थितानां समेषाम् आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति। प्रति रविवासरं ते अस्माभिः सह संयोजिताः सन्त कविता माध्यमेन तत्र उपस्थितानां समेषाम् अतिथीनां श्रोतृवर्गाणां स्वागतं कुर्वन्ति। इति हेतोः तेषाम् अपि कार्यक्रमस्य प्रारम्भे अहं तेषां चरणकमलयोः नतिततिः विनिवेदयामि अपि च तेषाम् अभिवन्दनं करोमि। भवन्तः जानन्ति अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः ते भवन्ति छात्रवत्सलाः छात्राणां कृते दत्तप्राणाः छात्राणां कथम् उपकारः भविष्यति इति एतदर्थं ते सदैव यतमानाः भवन्ति। ते भवन्ति आशु कवयः अलङ्कारशास्त्रे कृतभूरि परिश्रमाः अस्माकं ज्येष्ठ भ्रातरः बुद्धेश्वर षडङ्गी महोदयाः तेषामपि अत्र कार्यक्रमस्य प्रारम्भे स्वागतं करोमि। महदिदं सौभाग्यम् अद्य अस्माकं ये भवन्ति आधारपुरुषाः ते अस्माकं समेषां परिचिताः यथा भवन्तः श्रुतवन्तः। इतः पूर्वम् अत्र ते तेषां व्याख्यानम् उपस्थापितवन्तः परन्तु तेषां व्याख्यानम् अस्माभिः श्रुतं जगन्नाथ प्रसादात्। इदानीं तु काशीतः ते विश्वनाथस्य प्रसादात् ते अत्र विषयम् उपस्थापयिष्यन्ति। अद्य तेषां विषयः वर्तते मल्टीडिसिप्लिनरी रिसर्च इन संस्कृत ग्रामर संस्कृत व्याकरणे बहुविषयक गवेषणा इति विषयं ते अत्र उपस्थापयिष्यन्ति। यथा भवन्तः जानन्ति व्याकरणे छात्राः विषयं तत्र कस्मिन् विषये ते गवेषणं करिष्यन्ति इति विषये छात्राणां मनसि महती चिन्ता वर्तते। अत्र ये सर्वे अस्माकं शोधछात्राः सन्ति मार्गदर्शकाः मार्गनिर्देशकाः अत्र उपस्थिताः सन्ति मन्ये तेषां महान् उपकारः भविष्यति अद्य विषयस्य श्रवणात् अनन्तरम्। इति हेतोः तेषां परिचयस्य आवश्यकता नास्ति यतोहि ते भवन्ति अस्माकं परिवारस्य सदस्याः। इतः पूर्वं बहुवारं ते अत्र तेषां वक्तव्यम् उपस्थापितवन्तः। इति हेतोः तेषां प्रियव्रत मिश्र महोदयानाम् इदानीम् अहं स्वागतं करोमि। भवन्तः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं सूचयामि ते प्रियव्रत मिश्र महोदयाः श्री जगन्नाथ संस्कृत विश्वविद्यालये एसोसिएट प्रोफेसर रूपेण कार्यं कृतवन्तः। कियद्दिनात् प्राक् इदानीं ते बनारस हिंदू विश्वविद्यालये व्याकरण विभागे ते कार्यरताः सन्ति। इति हेतोः व्यासश्री परिवार पक्षतः तेषाम् अहं स्वागतं करोमि अभिवन्दनं च करोमि। अस्तु ते भवन्ति अद्य अस्माकम् आधारपुरुषः। अद्य अस्माकं सौभाग्यात् अस्माकं भारत सर्वकारस्य ये शिक्षा विभागीय मन्त्रिणः सन्ति धर्मेन्द्र कुमार प्रधान महोदय तेषां पीएस महोदयाः अपि अस्माभिः संयुक्ताः सन्ति नृसिंहचरण धळ महोदयाः तेषामपि स्वागतं वयं कुर्मः। ते अपि अस्माकम् उत्कलस्य वरिष्ठाः विद्वांसः सन्ति। नृसिंह धळ बाबूଙ୍କୁ आमे स्वागत करुछु। We welcome Nrsinga Dhal, PS to Dharmendra Pradhan. Now the program can go ahead. अस्तु तर्हि नृसिंह कुमार धल महोदयानाम् अपि अत्र अहं स्वागतं करोमि व्यासश्री परिवार पक्षतः। पुनश्च अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं प्रति रविवासरं शृङ्गेरी प्रदेशतः ये वैदिकमङ्गलम् उपस्थापयन्ति ते भवन्ति अस्माकम् अनुजकल्पाः।
दुर्गाशरणरथ महोदयः तेषामपि कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि। तर्हि आगच्छन्तु, इदानीं वयं प्रकृतम् अनुसरामः। अद्य अस्माकम् आचार्यः प्रमोदचन्द्र मिश्र महोदयः अस्माभिः सह संयोजिताः सन्ति। अत्र उपस्थितानां समेषां तत्र विदुषां ते स्वागतं करिष्यन्ति। आचार्यः। चतुर्मुख मुखं भोज वनहंस वधर्मम मानसे राजतां नित्यं सर्वशुक्ला सरस्वती परम वन्दनीयाः अस्माकम् अध्यक्षपादाः वन्दनीयाः कुलपति प्रवराः आचार्यः हरे कृष्ण शतपथी महाभागाः उपस्थिताः व्यासश्री परिवारस्य सर्वे सदस्याः सम्प्रति व्यासश्री ज्ञानदीप व्याख्यानमालायाः तृतीय भागस्य भारतीय ज्ञान परंपरायाः एकादशे व्याख्याने उपस्थितानां सर्वेषां स्वागतं क्रियते। ख्याताः वाग्मिनः विद्वांसः संस्कृत जगति जेषां नाम तु अमृतायमानमस्ति। एवं भूतानां विद्वद्वराणाम् आचार्य हरे कृष्ण शतपथी महाभागानाम् आदौ वयं स्वागतं कुर्मः। जेषां मनोज्ञारमणीय वाणी समस्त चित्तं कुरुते प्रमत्तं सुस्वागतं स्वागतमत्र तेषां सतां हरे कृष्ण महोदयानाम्। एवं भूताः कुलपति प्रवराः आचार्यः हरे कृष्ण शतपथी महाभागाः एते तु विश्वविख्याताः वाग्मिनः जेषां मनोज्ञ वाणी श्रवणेन सर्वेषां चित्तं प्रमत्तं भवति। सभास्थले वयं पश्यामः, अस्माभिश्च पूर्वं दृष्टम्, अरे शतपथी महोदयाः कथयिष्यन्ति, ते तदर्थं धावन्तः जनाः तदा आगच्छन्। एवं भूताः वाग्मी प्रवराः अस्माकम् अध्यक्षाः जेषां कण्ठतः किमपि श्रोतुम् अपूर्वः कोऽपि सुयोगः अस्माभिः प्राप्तोऽस्ति तेषां विद्वद्वराणां वयं स्वागतं सुस्वागतं व्याहरामः। अद्य यः विषयः वर्तते तदर्थं ये सन्ति अस्माकम् आधारपुरुषाः प्रियव्रत मिश्र महोदयाः शब्दशास्त्र विशारदाः तेषाम् अस्मिन् प्रसंगे वयं स्वागतं कुर्मः। श्री प्रियव्रत मिश्राणां शब्दशास्त्र विपश्चितां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। व्यासश्री ज्ञानमण्डपे वयं प्रियव्रत मिश्र महोदयानां स्वागतं कुर्मः। पुनश्च स्वागतं कुर्मः अस्माकं समन्वयकवर्याणां बुद्धेश्वर षडङ्गिनां जेषां प्रचेष्टया अयं कार्यक्रमः निर्विघ्नं प्रसरति। यथा कालं प्रारभते यथा कालं च समाप्तिमेति निरन्तरतया समग्र विश्वं आहिण्य जैः विद्वद्वराणां चयनं कृतं। तेषां किं रात्रौ निद्रा अस्ति? नहीं, स्वप्नेऽपि ते व्यासश्री सभां पश्यन्ति। एवं भूताः समन्वयकवर्याः बुद्धेश्वर षडङ्गिनः तेषां वयं स्वागतं कुर्मः। रात्रौ न निद्रा विदुषाञ्च येषां स्वप्नेऽपि ये व्यासकथा प्रसक्ता सुस्वागतं स्वागतमत्र तेषां बुद्धेश्वराणां कविशेखराणाम्। एवं भूतां समन्वयकवर्याणां स्वागतम् अस्माभिः कृतं। सम्प्रति जे संयोजनां कुर्वन्ति ते सर्वदा मधुरवाचः
प्रशांत कुमार महला महोदयाः तेषां वयं स्वागतं कुर्मः। मधुर मधुर वाण्या जे सभा योजनोत्का सुललित हृदयार्द्रा नाम तो जे प्रशान्तः जे नामतः प्रशान्तः अतीव प्रशांत रूपेण जे सभां संयोजनां कुर्वन्ति। मधुमय वचनानां स्वागतं चात्र तेषां सदसि विनय भाषा योजकानां हिजूनाम्। पुनश्च वयं पश्यामः समग्र विश्वस्य संस्कृतानुरागिणः अत्र संयुक्ताः भवन्ति। किमर्थं न एवं भूतं किमपि अनुष्ठानं यत्र प्रति रविवासरम् अपूर्वः कार्यक्रमः क्रियते, न कदापि कस्यचित् विषयस्य पुनरुपस्थापनं। सर्वदा नवीनाः विद्वांसः संयुक्ताः भवन्ति, नवीनाः विषयाः एव आगच्छन्ति। तदर्थम् अनेके विद्वांसः अत्र संयुक्ताः सन्ति समग्र देशस्य देशाद् बहिश्च। अतः सर्वेषां वयमत्र स्वागतं कुर्मः। इह सदसि बुधेन्द्रा जे मुदा भान्ति शुद्धा। इह सदसि जे बुधेन्द्राः शुद्धाः सन्तः पवित्र भावनया अत्र भान्ति सभायाम्। यह सदसि बुधेन्द्रा जे मुदा भान्ति शुद्धा नव नव विषयाणां जे रसं पातुमुत्का नव नव विषयाणां रसं पातुं जे उत्कण्ठिताः भवन्ति। निज सदनगता जे मण्डयन्ते सभाङ्नः निज सदनगताः ते भवन्ति, स्वगृहे तिष्ठन्ति, परन्तु अस्माकं सभां मण्डयन्ति। एवं भूतेन विरोधाभास अलङ्कारेण सम्प्रति तेषां स्वागतं वयं कुर्मः। इह सदसि बुधेन्द्रा जे मुदा भान्ति शुद्धा नव नव विषयाणां जे रसं पातुमुत्का निज सदनगता जे मण्डयन्ते सभाङ्नः सुरगिरि रसिकानां स्वागतं चात्र तेषां। जयतु भारतं जयतु संस्कृतम्। वयं कृतार्थाः आचार्याः भवतां स्वागतेन वयं सर्वे समृद्धाः। भवतां आशीर्वचनं भवताम् आशीर्वाद अस्माकं समेषाम् उपरि तिष्ठतु इति अस्माकं प्रार्थना। व्यासश्री परिवार पक्षतः आचार्याणां कृते पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। इदानीं मन्ये अस्माकं सभापतयः अस्माभिः सह संयोजिताः न सन्ति, तर्हि वयं ते आगमिष्यन्ति। इदानीं तु प्रियव्रतस्य व्याख्यानं चलति। इदानीं वयं प्रकृतम् अनुसरामः। अद्य जे भवन्ति अस्माकम् आधारपुरुषाः ते भवन्ति अस्माकं समेषां परिचिताः डॉक्टर प्रियव्रत मिश्र महोदयाः। ते न केवलं व्याकरणशास्त्रेषु धुरिणः, न केवलं प्रसिद्धाः वैयाकरणाः, नैकेषु शास्त्रेषु तेषाम् अबाधा गतिः विद्यते। ते भवन्ति कवितल्लजाः, कवितां लिखन्ति, अपि च तेषां बहुविधाः गुणाः तत्र विद्यन्ते। तर्हि आगच्छन्तु। इदानीम् अहं व्यासश्री परिवार पक्षतः महोदयानां स्वागतं करोमि। ते तेषां विषयम् उपस्थापयन्तु। तेषां विषयः वर्तते मल्टीडिसिप्लिनरी रिसर्च इन संस्कृत ग्रामर। अस्तु। तन्मोहतमोपहं पशुपते यल्लक्षणं तावकं सर्वं पाणिनिबद्धमित्यधिगतं येनाद्वितीयोऽसि च यन्माहात्म्यवशात् उदेति च परा वाक् वाच्यवैचित्र्यस्तुः तन्मे संविद्धि सामरस्य मधुना पुष्णातु लोकोत्तरम् कलयतु कुशलं नः कोऽपि कारुण्यराशिः। अधिसभं बिभ्राजमानेभ्यः सर्वदा व्यासश्री परिवारस्य ये हितचिन्तकाः हितैषिणः न केवलं व्यासश्री परिवारस्य अपि तु संस्कृतस्य संस्कृतजगतः ये हितचिन्तकाः येषां वाग्वैखर्या सर्वेपि आप्लाविताः भवन्ति। अलङ्कारशास्त्रेषु कृतश्रमाः नैकविद्याप्रवीणाः अस्माकं समेषामपि उपास्याः
परिवारस्यास्य सम्पूर्णस्य संस्कृतजगतः ये पूज्याः आचार्याः सभायाः अस्याः अध्यक्षवर्याः प्रोफेसर हरे कृष्ण शतपथिवर्याः तेषां चरणनलिनयोः नमो वाकं प्रशास्य अत्र समुपस्थिताः सन्ति सभायाम् अस्याम् अस्य परिवारस्य प्रमुखत्वेन आशीर्वचसा ये सर्वदा सर्वान् अनुगृह्णन्ति कवितल्लजाः आशुकवयः इति प्रथितनामानः आचार्याः प्रोफेसर प्रमोद चंद्र मिश्र महाभागाः तांश्च प्रसंगेऽस्मिन् प्रणिपत्य अस्य कृत्स्नस्य कार्यजातस्य ये सूत्रधाराः येषां सत्सङ्कल्पेनैव मन्ये पञ्चवर्षाणि अतीतानि प्रायशः कोरोना कालतः इयं वाक् वैखरी यात्रा प्रतिरविवासरं प्रवर्तते सति काठिन्ये अपि प्रतिरविवासरं प्रवर्तते तत्तादृशाः बद्धपरिकराः अस्मत् गुरुकल्पाः निखिलेपि राष्ट्रे प्रथितनामानः आचार्याः प्रोफेसर बुद्धेश्वर षडङ्गिवर्याः तांश्च प्रसङ्गेऽस्मिन् प्रणिपत्य एवं च अस्य कार्यजातस्य अस्याः व्याख्यानमालायाः ये चिर संयोजकाः तत्तादृशाः अस्मदग्रजाः अस्मासु नितरां प्रीतिम् आवहन्ति शब्दशास्त्रचणाः मधुरभाषिणः स्मेराननाः आचार्याः प्रोफेसर प्रशांत कुमार महलावर्याः तेभ्यश्च प्रसंगेऽस्मिन् नतिततिः समर्प्य इतरेभ्य समेभ्योऽपि विद्वत्तल्लजेभ्य विद्वन्मचर्चिकाभ्यः स्वस्वशास्त्रेषु स्वस्वविषयेषु कृतभूरिश्रमेभ्यः समेभ्योऽपि उपास्येभ्यः आचार्येभ्यः प्रसंगेऽस्मिन् प्रणतिततिः विनिवेद्य इतरेभ्यः अधिजिगांसमानेभ्यः छात्रेभ्यः शुश्रूषुभ्यः छात्रेभ्यः शुभकामनाः वितीर्य किञ्चित् विशेषमेन आत्मा व्यापारयामि आचार्याणाम् आदेशेन आचार्याणाम् अनुज्ञया योऽयं विषयः अत्र आचार्यैः प्रदत्तः सोऽयं विषयः नितान्तम् अधुना अस्मिन् काले अद्यत्वे विशेषतः संस्कृतक्षेत्रे शोधकर्मणि नितान्तम् एतादृशः कश्चन विषयः आवश्यकः यतोहि या परंपरा शोधपरंपरा अस्माकं शास्त्रीयपरंपरा आसीत् पूर्वं सा परंपरा यद्यपि तदानीं बहु महत्वपूर्णा परंपरा आसीत् बहु प्राचीना परंपरा आसीत् परन्तु कालक्रमेण सा शोधपरंपरा क्षीणा संजायमाना दृश्यते अतः इदानीम् अद्यत्वे यादृशी परंपरा शोधक्षेत्रे दृश्यते तादृशी परंपरा संस्कृतक्षेत्रेपि नूनं स्यात् तदर्थं अयं कश्चन प्रयासः इदानीं संस्कृत विश्वविद्यालयैः सर्वत्र क्रियते यतोहि विमर्शात्मकम् अध्ययनं तुलनात्मकम् अध्ययनम् इति संस्कृतक्षेत्रे गवेषणायाम् अयं कश्चन पक्षः आगतः येन शोधस्य यन्माहात्म्यं स्यात् शोधस्य यः स्तरः स्यात् स स्तरः नितरां क्षीणः सञ्जातः तस्मात् एतादृशस्य यतोहि अस्माकं या शास्त्रीय परंपरा विद्यते सा परंपरा स्वतः एव बहुविषयक परंपरा अस्माकम् आचार्यैः सहस्रवर्षेभ्यः पूर्वं यथा शास्त्रं तैः उपन्यस्तं यथा शास्त्रं तैः निगदितं तत् सा परंपरा एव बहुविषयिणी परंपरा भवति यतोहि इदानीम् एकं विषयं यदि आचार्याः विवृण्वन्ति
तत्र बहुविषयाणाम् आगमनं भवति। चिन्तयन्तु इदानीं शब्दशक्तिविषये शक्तिः लक्षणा व्यञ्जना इति यः विषयः स विषयः सर्वेषु शास्त्रेषु प्रायशः दरीदृश्यते। तर्हि सः विषयः आचार्यः यदा पाठयति स्म तदानीं लक्षणाविषये आलङ्कारिकाणां किं मतं, तत्र नैयायिकाः किं ब्रुवन्ति, तत्र वैयाकरणानां किम् अभिमतं, तत्र मीमांसकाः किम् अभिप्रयन्ते इति सर्वान् विषयान् समालोड्यैव तं विषयं सः परिचाययति स्म। अतः अस्माकं या अध्ययन परंपरा आसीत् सा परंपरा एव बहुविषयक परंपरा आसीत्। परन्तु गते काले सा परंपरा टीका संपत्तिः या अस्माकं विद्यते शास्त्राणां, तत्रापि पश्यामश्चेत् बहुविषयाणामेव चर्चा तत्र भवति। एकस्य विषयस्य एकस्मिन् विषये विवृण्वान् सः आचार्यः विषय की चर्चा यत्र यत्र शास्त्रेषु भवति, अतः यत्र यत्र शास्त्रकाराः यथा यथा ब्रुवन्ति तत् सर्वमपि तत्र समानीय तत्र तद्विषये चर्चां कृत्वा पुनः सः उपदिशति स्म यद् अत्र इत्थं निष्कर्षः इत्थं भवति इति। अतः अस्माकं या शास्त्रीय परंपरा दृश्यते सा परंपरा एव बहुविषयक परंपरा। अतः इदानीं या शोध परंपरा तत्र संस्कृते विशेषतः शास्त्रेषु यदा वयम् अनुसन्धानं कुर्मः तदानीम् अस्माकं कृते अस्मभ्यं तथा काठिन्यं न दृश्यते। परन्तु गते काले तत्र अनायासेन कथं कार्यं समापयेयम् इति चिन्तया वा अधिकम् आयासं को वा स्वीकुर्यात् इति मनसि निधाय वा काचित् परंपरा समागता, विमर्शः, तुलनात्मकम् अध्ययनम् इत्यादिकं, येन शोधस्य स्तरः संस्कृते किञ्चित् क्षीणः सञ्जातः। तस्मात् IKS इत्यादि विषयेषु अथवा विशेषतः विज्ञानक्षेत्रे एतत् इंटरडिसिप्लिनरी एंड मल्टीडिसिप्लिनरी रिसर्च इति विषये तत्र इदानीं तद्विषये एव तत्र अनुसन्धानं प्रवर्तते। तद् सर्वैः अपि अस्माभिरपि संस्कृतज्ञैः तादृशम् अनुसन्धानं शोधः अस्माभिः कर्तव्यः इति तत्तत् विश्वविद्यालयानां कर्तृपक्षाणां निर्देशो दरीदृश्यते। अतः एषा परंपरा न अस्माकं कृते नवीना, अपि तु एषा परंपरा अस्माकीना एव। तथापि तद्विषये अस्माकं कथंकारं मतिः स्यात् इति वयं किञ्चित् अद्य चर्चयामः। तत्र विशेषतः इंटरडिसिप्लिनरी रिसर्च एंड मल्टीडिसिप्लिनरी रिसर्च अस्मिन् विषये कश्चन सूक्ष्मः भेदः अस्माभिः ज्ञातव्यः। यतोहि स विषयः एव किम् इंटरडिसिप्लिनरी, किम् अन्तःविषयक शोधः, अन्तःविषयकम् अनुसन्धानं, बहुविषयकम् अनुसन्धानं किमिति वयम् आदौ किञ्चित् जानीमः। तदनन्तरं कथंकारम् अस्माकं प्रवृत्तिः स्यात् इति किञ्चित् तत्र चर्चयामः। तत्र अन्तर्विषयक अध्ययनं यद् भवति, इंटरडिसिप्लिनरी रिसर्च यद् भवति, तत्र अनेक विषयाणां विमर्शं कृत्वा चर्चां कृत्वा तत्र समग्रम् एकं ज्ञानं प्रस्तूयते। निष्कर्षतया बहु विषयाणां चर्चां कृत्वा तत्र निष्कर्षतः एकं मतं, एकः निष्कर्षः तत्र प्रस्तूयते। यथा किञ्चित् उदाहरणपुरस्सरं यदि विवक्ष्यामि, इदानीं शाब्दबोधविषये विशेषतः न्यायशास्त्रे, मीमांसाशास्त्रे, पदवाक्यप्रमाणशास्त्रेषु, न्यायमीमांसा व्याकरणेषु शाब्दबोधविषये बहुविध चर्चाः सञ्जायन्ते। इदानीं शाब्दबोधविषये
धातोः कः अर्थः, प्रत्ययस्य को अर्थः, पुनः धातोः तत्र तेषु कस्य प्राधान्यं भवति, कस्य केन सह सम्बन्धः इति आदौ विमृश्य इदानीं यथा व्याकरणमते धातोः फलं व्यापारः इति अर्थद्वयं, तिङः कर्तृकर्मसंख्याकालाः इति अर्थाः। एषु षट्पदार्थेषु व्यापारस्यैव प्राधान्यं। तत्र कर्तुः कुत्र अन्वयः, कर्मणः कुत्र अन्वयः, संख्यायाः कुत्र अन्वयः, कालस्य कुत्र अन्वयः इति चर्चा प्रवर्तते शास्त्रे। महती चर्चा तत्र प्रवर्तते। भूषणसारादिषु ग्रन्थेषु, मञ्जूषादिषु ग्रन्थेषु महती चर्चा तत्र प्रवर्तते। एवञ्च तत्र बहु दार्शनिकानां मतम् उपन्यस्य, बहूनाम् आचार्याणां मतम् उपन्यस्य, पुनः निष्कर्षतः उच्यते यद् व्यापारः धात्वर्थ एव भवति, तस्य इदानीं व्यापारस्यैव प्राधान्यं भवति, शाब्दबोधे च व्यापारमुख्यविशेष्यकबोधो भवति इति उच्यते। एवं विधं यद् अनुसन्धानं भवति, अहं तु किञ्चित् आदौ एतद् वक्तुम् उत्सहे यदत्र अहं प्राचीनदृशा कथम् अन्तःविषयकं वा बहुविषयकं अनुसन्धानं भवितुम् अर्हति इति किञ्चित् विवक्षुरस्मि। पुनः कालान्तरे आधुनिकपि व्याकरणेन सह अन्यविषयाणां कथं संसर्गः भवति, सम्मेलनं भवति, तदपि किञ्चित् विवक्षुरस्मि। आदौ किञ्चित् शास्त्रीयं, किञ्चित् प्राचीनधाराम् अनुसृत्य किञ्चित् वदामि। एवञ्च इदानीं तर्हि शाब्दबोधविषये पदार्थानां विमर्शं कृत्वा धातोः कः अर्थः, प्रत्ययस्य को अर्थः, तत्र तेषु कुत्र कस्य केन सह अन्वयः, तेषु कस्य पदार्थस्य प्राधान्यम् इत्यादिकं विमृश्य तत्र बहुविधानाम् आचार्याणां मतम् उपन्यस्य अन्ते पुनः कश्चन निष्कर्षः तत्र भवति यद् एतद् अत्र व्यापारमुख्यविशेष्यकबोधो भवति। एवं च चैत्रः ओदनं पचति इत्यादिषु स्थलेषु चैत्रकर्तृक ओदनकर्मक विक्लित्यनुकूलो व्यापारः इति इत्थम् एवं विधः शाब्दबोधो भवति वैयाकरणानां मते इति निष्कर्षतया कश्चन किञ्चित् सामग्रिकं ज्ञानं तत्र उपस्थाप्यते। तद्भवति इंटरडिसिप्लिनरी एजुकेशन रिसर्च, अन्तःविषयकम् अनुसन्धानं। बहुविषयकम् अध्ययनं नाम तत्र कश्चन विषयः एव भवति, कान्सेप्ट् यत् उच्यते साइंस इत्यादिषु कान्सेप्ट् इति उच्यते। इदानीं मानविकव्यवहारः इति कश्चन विषयः एव। तस्मिन् विषये साइकोलॉजी मध्ये किम् उच्यते, अनन्तरं मेडिकल मध्ये किम् उच्यते, अनन्तरं इकोनॉमिक्स मध्ये किम् उच्यते, होम साइंस इत्यत्र किम् उच्यते इति तत्र तत्र समेषां मतानां संकलनं भवति। तद् भवति मल्टी विषयः एकः एव, तत्र मल्टी डिसिप्लिनरी बहुविषयाणां तत्र चर्चा भवति, बहुविषयाणां चर्चा भवति। यथा संस्कृते वयम् इत्थं स्वीकर्तुं शक्नुमः। इदानीं प्रमाणम् इति चिन्तयन्तु। इदानीं प्रमाणविषये सर्वेषु शास्त्रेषु प्रमाणविषये चर्चा दृश्यते। तत्र न्याय वैशेषिके तावत् चतुर्विधं प्रामाण्यम् अङ्गीकुर्वन्ति, सांख्ये त्रिविधं प्रमाणम् अङ्गीकुर्वन्ति, व्याकरणे पञ्च वा षड् वा इति चिन्तयन्ति, अभ्यासस्य प्रामाण्यं वैयाकरणाः अभ्युपयन्ते, एवञ्च अदृष्टस्यापि प्रामाण्यम् अङ्गीकुर्वन्ति। इत्थञ्च प्रमाणम् इति विषयम् उपन्यस्य तत्र तत्र विषयेषु तत्र तत्र शास्त्रेषु कथं प्रमाणविषये सर्वेषां मतानां तत्र संकलनं तद्भवति अनुसन्धानं, बहुविषयणी गवेषणा वा इति वक्तुं शक्यते। एवञ्च संस्कृते बहुविषयकं यद् अनुसन्धानं इति उच्यते, तद्विषये महान् अवकाशो दृश्यते। यतोहि अत्र सर्वेषु शास्त्रेषु प्रायशः विषयाः समानाः उपन्यस्यन्ते।
इदानीं तत्तद् विषये इदानीं यथा मया आदावेव उदाहरणतया मया प्रस्तुतम्, इदानीं शब्दशक्ति विषये अविधा लक्षणा व्यंजना इति विषये प्रायशः सर्वेषु शास्त्रेषु चर्चा दृश्यते। विशेषतया अलंकार शास्त्रे, व्याकरणे, न्याये एवं च इतरेषु दर्शनेष्वपि एतेषां विषये चर्चा दृश्यते एव। तत्र लक्षणा विषये आलङ्कारिकाणां भिन्नं मतं, वैयाकरणानां तत्र भिन्नं मतं। वैयाकरणा तत्र लक्षणां न अभ्युपयन्ते, अपि तु प्रसिद्ध अप्रसिद्ध शक्तित्वेन तत्र शक्तेः एव द्वैविध्यं कल्पयन्ति। इत्थञ्च यदि प्राचीन विषयमपि वयं स्वीकुर्मश्चेदपि तत्र बहुविषयकम् अध्ययनं कर्तुं शक्यते। एकं विषयम् अङ्गीकृत्य शब्दशक्तिः, इदानीं शब्दशक्तिः इति विषयम् अङ्गीकृत्य तत्र तत्र शास्त्रेषु तत्र दर्शनेषु कथंकारम् आचार्याणां मतमस्ति, तत्र कथं पुनः उत्तरवर्तिनः आचार्याः तन्मतं खण्डयन्ति, तत्र किम् उदाहरणं प्रदर्शयन्ति, तेषाम् उदाहरणानां पुनः कथंकारं समन्वयः भवितुम् अर्हति, प्राचीनमते वा अर्वाचीनमते वा इति एतादृशान् विषयान् वयं स्वीकृत्यापि बहुविषयकम् अध्ययनं कर्तुं, इदानीं शब्दशक्ति विषये न्याय व्याकरण मीमांसादिषु कथं विमर्शः इति स्वीकृत्य तत्र तद्विषयेपि महती चर्चा कर्तुं शक्यते। एकं ग्रन्थमहम् अत्र उदाहर्तुम् इच्छामि, उज्जिहीर्षामि, यत् शाब्दबोधविमर्शः इति कश्चन ग्रन्थः NSR ताताचार्य महोदयाः, ये षड्दर्शन आचार्याः दक्षिणेषु प्रसिद्धाः आसन्, इदानीं दिवं जग्मुः, NSR ताताचार्य महोदयाः, तेषां शाब्दबोधविमर्शः इति ग्रन्थं सकृत् सर्वेपि विद्वत्तल्लजाः अवलोकयन्तु अवश्यमेव। तत्र शाब्दबोधविमर्शः इति विषये वोल्यूम् त्रयं, तत्र 3 वोल्यूम्स्, तत्र सहस्राधिकानि पुटानि तत्र तस्मिन् ग्रन्थे सन्ति। तत्र शाब्दबोधविषये आदौ पदस्य किं स्वरूपं स्यात्, तत्र पदस्वरूपविषये नैयायिकानां किं मतं, नैयायिकेषु अपि रघुनाथशिरोमणेः किं मतम्, अथवा गङ्गेशोपाध्यायस्य किं मतम्, अथवा अन्य नैयायिकानां किं मतम् इति तत्र पदविषये, तत्र पुनः मीमांसकेषु खण्डदेवमिश्रस्य किम् अभिमतं, कुमारिलभट्टस्य किम् अभिमतं, मण्डनमिश्रस्य किम् अभिमतम् इति मीमांसकानुमतं पदं किम्। तत्र पुनः वैयाकरणेषु पदस्य स्वरूपं पाणिनिः कथम् अभिप्रैति, तत्र वार्तिककाराणां कः आशयः, भाष्यकारः पतञ्जलिः तत्र किं ब्रवीति, एवं च इतर नागेशप्रभृतयः अर्वाचिनाः वैयाकरणाः किम् अभिप्रयन्ति इति विषये, पद इति विषयेपि 100 पुटानि ते लिखन्ति। तथैव वाक्यं किं, वाक्यस्य स्वरूपं किं स्यात्, नैयायिकाः किम् अभिप्रयन्ति, पदसमूहः वाक्यम् इति गौतमीयसूत्रं। तर्हि पदसमूह वाक्यं चेत् गच्छामि पर्वतः अग्निः इति पदसमूह वाक्यं स्याद् वा इति चेत् पुनः तत्र चर्चा प्रवर्तते। एवं च तत्र आकांक्षा योग्यता इत्यादिकं स्यात् इति तत्र नैयायिकेषु मतभेदाः वाक्यविषये किम् अस्ति, कः आचार्यः कथम् अभिप्रैति। तथैव अग्रे गत्वा पुनः पदविषये मीमांसकानां कः अभिप्रायः, वैयाकरणानां कः अभिप्रायः, वार्तिककाराः किं वाक्यविषये, वाक्यस्य स्वरूपम् एकतिङ् वाक्यं वा इति बहुविधं लक्षणं तत्र वार्तिककारैः अथवा भाष्यकृद्भिः उपन्यस्तं, तद्विषयेपि पुनः विवृण्वन्ति। एवं च पदस्य स्वरूपं किं, वाक्यस्य स्वरूपं किं, प्रकृतिः का भवति, प्रत्ययस्य स्वरूपं किम् इति आदौ एकस्मिन् प्रायशः 500 वा 600 पुटानि केवलं शब्दः कः, पदं किं, वाक्यं किम् इति कुलङ्कषं विषयम् उपन्यस्य तत्र एतेषां स्वरूपं तैः निर्धारितम्। अवश्यं
शास्त्र मनन मानसाः भवन्तः विद्वत्तल्लजाः सकृत् अवश्यम् अवलोकयन्तु तं ग्रन्थं। तेन भवतां सर्वेषामपि तद् ज्ञानं भवति यत् वस्तुतः पदं किम् उच्यते। अस्तु सुप्तिङ्गन्तं पदमिति पाणिनिना प्रोक्तम्, एकतिं वाक्यमिति वार्तिककृद्भिः उक्तं, परन्तु वस्तुतः किं पदस्य स्वरूपं स्यात्, किं वाक्यस्य स्वरूपं स्यात् इति तत्र शाब्दबोधमीमांसा इति ग्रन्थे आदौ तत् उपन्यस्य, पुनः तत्र पदसमूहः वाक्यं चेत् पुनः पदस्य एकस्य पदस्य अपरेण पदेन सह कथम् अन्वयः, कथं तत्र परस्पर संसर्गः जायते, संसर्गे खलु शाब्दबोधः जायेत। अतः कथंकारं पदेषु अन्वयः, पदानाम् अन्वयः अन्वेषति, पुनः तत्र शाब्दबोधः कथं, तत्र नैयायिकाभिमतं किं, नैयायिकेषु अपि प्राचीननैयायिकाः भिन्नं वदन्ति, आधुनिकाः नव्यनैयायिकाः अन्यथा प्रतिपादयन्ति, मीमांसकेषु अपि तथैव प्राचीनाः नव्याः, वैयाकरणेषु अपि तथैव, एवं कुलङ्कषं तैः तत्र विवृतं दृश्यते। मन्ये बहुविषयकम् अध्ययनम् इति यद् अस्माभिः एषु दिनेषु चर्च्यते, तत्र प्रकृष्टम् उदाहरणं भवति शाब्दबोधमीमांसा NSR ताताचार्यवर्याणां महताम् आचार्याणां भवति। इत्थं च प्राचीन धारायां प्राचीनविषये यदि वयं चर्चयामः तदानीम् अस्माकं शास्त्रे बहवः तादृशाः विषयाः सन्ति यत्र बहूनाम् आचार्याणां, बहूनां शास्त्राणां, बहूनां दर्शनानां मतम् अङ्गीकृत्य वयं बहुविषयकम् अध्ययनं कर्तुं शक्नुमः इति इयम् अस्ति प्राचीनधारा, मल्टीडिसिप्लिनरी रिसर्च इति। इदानीम् आधुनिकधारायां यदि गच्छामः, व्याकरणे महती संभावना दृश्यते, विशेषतः यतोहि इदं व्याकरणं परिष्कृतं व्याकरणम् इति सर्वैः अपि अङ्गीकृतं, पाणिनीयं व्याकरणं सर्वेषु अपि व्याकरणेषु परिष्कृतम्, अत्र नियमाः परिष्कृताः सन्ति इति कृत्वा इदं व्याकरणं सर्वतोमुखेन उपयुक्तं, वैशिष्ट्यं च आवहति इति सर्वैरपि अङ्गीकृतम्। अतः भाषाविज्ञानदृष्ट्या अस्य व्याकरणस्य माहात्म्यं नितराम् अस्माभिः अनुभूयते। तत्र भाषाविज्ञाने विशेषतः चतुर्णां विषयाणाम् आधुनिके समये इदानीं भाषाविज्ञानमिति अपरं किञ्चित् एकं विशिष्टं विज्ञानम् अस्माकम् अध्ययनपरम्परायां दृश्यते। आधुनिकेषु विश्वविद्यालयेषु अपि भाषाविज्ञानं लिङ्ग्विस्टिक् इति वदन्ति, ततोपरि अपि आगतम् इदानीं कम्प्यूटेशनल् लिङ्ग्विस्टिक् इति। तत्र लिङ्ग्विस्टिक् इति यद् ते बहु तत्र विशेषतः भाषाविज्ञाने तावत् चतुर्णां विषयाणां विवरणं विशेषतः दृश्यते। आदौ ध्वनिविज्ञानं फोनोलॉजी, तदनन्तरं पदविज्ञानं मॉर्फोलॉजी, सिंटेक्स सिमेंटिक्स वाक्यविज्ञानम्, अनन्तरम् अर्थविज्ञानमिति। एवं च फोनोलॉजी, मॉर्फोलॉजी, सिंटेक्स सिमेंटिक्स इति एतेषां चतुर्णां विषयाणाम् अध्ययनं तत्र प्रवर्तते। वस्तुतः शब्दः कः, तत्र ध्वनेः किं माहात्म्यं, पुनः पदं किमुच्यते, वाक्यं किमुच्यते, पुनः शब्दात् यः अर्थः जायते स अर्थः कथम् उपपद्यते, एवं भाषासु कथं शब्दसामञ्जस्यं, सारूप्यं दृश्यते। इदानीं हिन्दीभाषायां यः शब्दः दृश्यते स शब्दः प्रायशः बहवः तादृशाः शब्दाः सन्ति ये शब्दाः हिन्दीभाषायां यथा सन्ति तथैव उत्कलभाषायामपि तथैव सन्ति एव। एवं च इदानीं तर्हि एवं च भाषयोः मध्ये कः संसर्गः, कः सम्बन्धः, तत्र ते चिन्तनं प्रवर्तयन्ति भाषाविज्ञानिनः। यद् अत्र ध्वनिविज्ञानस्य इदं माहात्म्यम् अस्ति, अथवा पदविज्ञानस्य
मॉर्फोलॉजी इत्यस्य इदं माहात्म्यमस्ति यद् एकस्यैव शब्दस्य भाषान्तरेपि इत्थं तत्र शब्दाः जायन्ते। तत्र एकस्य शब्दस्य अर्थः कथम् उपपद्यते, एकस्यां भाषायां यः अर्थः सैव अर्थः अपरस्यामपि भाषायां वा भिन्नः कश्चन अर्थो वा इति तत्र विस्तृतम् अध्ययनं प्रवर्तते। देवव्रतमहोदयाः एवञ्च विस्तृतम् अध्ययनं तत्र प्रवर्तते। वस्तुतः इदानीं ध्वनिविज्ञानं वा भवतु, फोनोलॉजी यद् इति उच्यते, अथवा मॉर्फोलॉजी पदविज्ञानं, सिंटैक्स वाक्यविज्ञानं, सिमेंटिक्स अर्थविज्ञानम् इति यत् सर्वम् उच्यते, वस्तुतः अस्माकं व्याकरणं यदि वयं पश्यामः तर्हि एतत् सर्वमपि आचार्यैः, सूत्रकारैः, वार्तिककृता अथवा भाष्यकृता वा एते सर्वेपि विषयाः तत्र प्रकारान्तरेण उपन्यस्ताः एव सन्ति। तर्हि विना व्याकरणं भाषाविज्ञानस्य अध्ययनं कथं सम्भवति? यतोहि मूलं तु अस्ति शास्त्रेषु अस्माकम्। अतः आधुनिकभाषाविज्ञाने अस्माकं पाणिनीयस्य व्याकरणस्य उपयोगित्वं अधिकतया दृश्यते। यतोहि तत्र भाषाविज्ञाने तावत् भाषाणां पारस्परिकः कः सम्बन्धः, पदानां कथमुत्पत्तिः, तत्र पदसमूहस्य वाक्यस्य कथं किं स्वरूपं, ततः अर्थः कथम् उपपद्यते इति ये विषयाः तत्र उपन्यस्यन्ते, ते सर्वेपि विषयाः वस्तुतः अस्माकम् आचार्यैः उपन्यस्ताः एव। सूत्ररूपेण वा कारिकारूपेण वा ते विषयाः उपन्यस्ताः एव सन्ति। किम् आङ्ग्लभाषया उच्यते चेत् तद् विज्ञानं, संस्कृतभाषया उच्यते चेत् तद् न विज्ञानं वा इति आदौ अस्माभिः चिन्तनीयम्। अतः आधुनिक भाषाविज्ञानं विज्ञानसन्दर्भे यदा वयं शोधं कर्तुं गच्छामः अथवा यदा अनुसन्धामः तदा पाणिनीयस्य व्याकरणस्य महत्त्वं तत्र समधिकतया दरीदृश्यते। तस्मात् आधुनिकभाषाविज्ञानस्य अध्ययनं वयं पाणिनीयव्याकरणदृशा तत् एकैकशम् अंशमपि अङ्गीकृत्य फोनोलॉजी इति एकः शोधः स्यात्, मॉर्फोलॉजी इति अन्यः शोधः स्यात्, सिंटैक्स इति अपरम् अनुसन्धानं स्यात्, सिमेंटिक्स इति अन्यः शोधः स्यात्। तेन विस्तृततया वयं पाणिनीयव्याकरणस्य चर्चां कृत्वा आधुनिकानां भाषाविज्ञानिनां कः अभिप्रायः, किम् अभिमतम् इति वयं तत्र सम्यक्तया उपन्यस्तुं शक्यते, येन न केवलम् अयं कश्चन शोधविषयः सम्यक् भवति इति न, परन्तु आधुनिकभाषाविज्ञानिनामपि अत्यन्त उपकाराय भविष्यति। यतोहि ते मूलं तथाविधं न जानन्ति। ये तावत् मूलं सम्यक्तया जानन्ति ते आगत्य संस्कृतज्ञानां सविधे पठन्ति। यथा भवन्तः जानन्ति, जॉर्ज कार्डोना इति प्रसिद्धाः भाषाविज्ञानिनः तत्र अमेरिका देशे आसन्, शिकागो मध्ये पेनिन्सिल्विया यूनिवर्सिटी मध्ये। ते तावत् प्रसिद्धाः, तदानीमेव ते प्रसिद्धाः भाषाविज्ञानिनः आसन्, परन्तु ते जानन्ति स्म यत् भाषाविज्ञानस्य मूलं पाणिनीयं व्याकरणं। तस्मात् ते आगत्य अत्र काश्यां 6 वर्षाणि पाणिनीयं व्याकरणं, रामप्रसाद महाशय अपरपाणिनित्वेन प्रख्याताः आसन् तदानीं, रामप्रसाद त्रिपाठिनः, तेषां सकाशात् 6 वर्षाणि पाणिनीयं व्याकरणं कुलङ्कषम् अधीत्य तत्र पाणिनि सर्वे इति बृहत्कायं पुस्तकं तैः रचितं, जॉर्ज कार्डोना महोदयैः। अतः ये आधुनिकभाषाविज्ञानिनः सन्ति ते सुतरां जानन्ति यत् भाषाविज्ञानस्य मूलं यदि ज्ञेयं, भाषाविज्ञानस्य स्वरूपं यदि यथायथम् अस्माभिः ज्ञेयं, तदानीं पाणिनीयं व्याकरणं नूनम् अवगाहनीयम् अस्माभिः इति ते सम्यक्तया जानन्ति। एवञ्च आधुनिकेषु अपि सन्ति तादृशाः बहवः भाषाविज्ञानिनः, गेरार्ड ह्वेट्, नोआम चोम्स्की इत्यादि प्रभृतयः, ये सम्प्रति प्रसिद्ध
भाषाविज्ञानित्वेन सम्पूर्णेऽपि विश्वे प्रथन्ते ते नितान्तं पाणिनीयं व्याकरणं तत्रत्यं सिद्धान्तं च अवगत्य पुनः आधुनिकभाषाविज्ञानदृशा कथंकारं तेषां समन्वयः भवति, कथंकारं इदानीं यत् उच्यते तत् कथंकारम् एतेन व्याकरणेन प्रभावितमस्ति इति सम्यक् तत्र स्वशोधेषु स्व अनुसन्धानेषु ते प्रतिपादयन्ति। एवं अग्रे गत्वा एतत्तु सामान्यं भाषाविज्ञानं जातं, ततोपरि इदानीं यदि चर्चां कुर्मश्चेत् ततोपरि कम्प्यूटेशनल् लिङ्ग्विस्टिक् संगणकीय भाषाविज्ञानम् इति उच्यते। तत्रापि पाणिनीयव्याकरणस्य महत्त्वं समधिकतया वयं द्रष्टुं शक्नुमः। यतोहि यत् कोडिङ्ग् लैंग्वेज कंप्यूटर् मध्ये संगणके यत् कोडिङ्ग् लैंग्वेज भाषा वर्तते तदर्थं यः सिद्धान्तः अपेक्षते अथवा यद् लॉजिक इति यत् उच्यते, यः तर्कः स तर्कः पाणिनीयव्याकरणे सम्यक्तया स तर्कः। यतोहि कर्तुरीप्सिततमं कर्म इति पाणिनिना उपन्यस्तं सूत्रं, कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात् इति इदमेव सूत्रं कर्मसंज्ञाम्, इदं सूत्रं कर्मसंज्ञा इत्युक्ते एवं कंडीशन्स् भवन्ति चेत् कर्म भवति, अन्यथा न भवति। यदि अस्ति चेत् तत्र अपवादसूत्रम् अग्रे पुनः वदति इति। एवं सर्वत्रापि उत्सर्गापवादन्यायेन इदं व्याकरणं तत्र व्यलेखि पाणिनिना इति। अयं संगणकस्य कृते, यतोहि संगणकं यन्त्रं भवति, तस्य स्वस्य प्रज्ञा न भवति, स्वस्य मतिः न भवति। यथा वयं कमाण्ड् दद्मः तथैव सः कार्यं कुरुते। अतः आधुनिक कम्प्यूटेशनल् लिङ्ग्विस्टिक् वा संगणकीयं यद् भाषाविज्ञानं तत्रापि पाणिनीयव्याकरणस्य महत्त्वम् अस्ति। न श्रूयते प्रियव्रत। सर्वमपि संगणकीयं यत् वर्तते मल्हार कुलकर्णी अनन्तरं बहवः तत्र संगणकीय भाषाविज्ञानिनः संस्कृतज्ञानं सविधे गत्वा व्याकरणं च अधीत्य तत्र संगणकीयं विज्ञानम् आश्रित्य ते पाणिनीयं व्याकरणम् आश्रित्य संगणकीय विज्ञानं प्रस्तुवन्ति। अतः तस्मिन् विषयेपि वयं संस्कृतज्ञाः यदि अस्माकं शोधः तद्दिशि भवेत्, तद्दिशि अनुसन्धानं यदि भवेत् तर्हि अस्माकं शोधे अस्माकम् अनुसन्धाने च नावीन्यम् आपतेत्। एवं बहवः तादृशाः विषयाः इतोपि सन्ति यत्र अस्माकम् अनुसन्धानं प्रवर्तेत। अतः आधुनिकधारायाम् एवं विधमपि पाणिनीयं व्याकरणम् आश्रित्य मल्टीडिसिप्लिनरी एजुकेशन् रिसर्च इति विषये वयं चर्चां कर्तुं शक्नुमः। विशेषतः व्याकरणसन्दर्भे भाषाविज्ञानम् आश्रित्य किञ्च इदानीं कोशादिकमपि तत्रापि कोशनिर्माणेपि पाणिनीयव्याकरणस्य आधुनिकशब्दावलीनिर्माणे, विशेषतः आधुनिकशब्दावलीनिर्माणे, यतोहि इदानीं बहूनि उपकरणानि तादृशानि सन्ति यत्र सशब्दः प्रयोगेन दृश्यते अथवा अस्माकं वाङ्मयेन दृश्यते, तर्हि शब्दावली निर्मेय, अतः तत्र व्याकरणस्य उपयोगिता दृश्यते। एवं च अस्माकं शोधः प्राचीनदिशि अपि बहुविषयकं भवितुम् अर्हति, आधुनिक दिशा अपि बहुविषयकम् अध्ययनं भवितुम् अर्हति इति सामान्यम् एतत् किञ्चित्
दिङ्मात्र निर्देशनम् अत्र अस्माभिः प्रस्तुतम्। इतोपि महान्तः विषयाः तत्र सन्ति। तद्विषये नूनमेव अग्रे ये शोधं कुर्वन्ति, ये शोधं चिकीर्षवः सन्ति, ते नूनं तद्दिशि प्रयतन्ते इति एतावन्मात्रम् उक्त्वा अत्र अवसरं कल्पितवद्भ्यः सुनामधन्येभ्यः कविप्रवरेभ्यः अस्मद्गुरुचरणेभ्यः षडङ्गिपर्येभ्यः प्रणतिततिः निवेद्य उपास्येभ्यः आचार्येभ्यः अलङ्कारशास्त्रमर्मज्ञेभ्यः अस्मद् उपास्येभ्यः आचार्येभ्यः सुनामधन्येभ्यः आचार्येभ्यः प्रोफेसर शतपथिवर्येभ्यश्च नमोवाकं प्रशास्य आशुकविभ्यः आचार्येभ्यः प्रमोदचन्द्रमिश्रवर्येभ्यश्च प्रणामाञ्जलिं विनिवेद्य अग्रजेभ्यः व्याकरणशास्त्रमर्मज्ञेभ्यः प्रशान्तकुमार महलावर्येभ्यश्च नतिततिः पौनः पुण्येन विनिवेद्य इतरेभ्यः समेभ्योऽपि विद्वान् मचर्चिकाभ्यः समानतन्त्रेण नमो भणितिं व्याहृत्य वाग्व्यापारात् व्याज उपसंजिहीर्षामि। अस्तु, तर्हि व्यासश्री परिवार पक्षतः भवतां कृते अहं धन्यवादं विनिवेदयामि। अद्य भवन्तः सम्यक् रूपेण अत्र मल्टीडिसिप्लिनरी रिसर्च, इंटरडिसिप्लिनरी रिसर्च विषये अत्र भवन्तः उपस्थापितवन्तः। तत्र भवन्तः अस्माकं प्राचीनकालादेव तत्र बहुविषयक गवेषणा विधि वा बहुविषयक बहुविषयणी गवेषणा या परंपरा अस्ति, अस्मिन् विषये भवन्तः सम्यक् उपस्थापितवन्तः। तत्र अनेके विषयाः सन्ति अस्माकं प्राचीन परंपरायां। तत्र जत्र अनेकं विषयं चर्चां कृत्वा एकः निष्कर्षः उपस्थाप्यते, स वा तद् भवति इंटरडिसिप्लिनरी रिसर्च इति भवन्तः उक्तवन्तः। यथा उदाहरण प्रसंगे तत्र वैयाकरणभूषण सारतः अत्र उपस्थापितवन्तः, यथा धातोः कः अर्थ, फलव्यापारौ धातु अर्थः, तत्र अत्र मीमांसकानां नये धातोः अर्थ कः, वैयाकरणाः किं स्वीकुर्वन्ति धातोः अर्थविषये, तत्र तिङ्गः चत्वार अर्थाः, तत्र कालस्य कुत्र अन्वयः, पुनश्च व्यापारेण सह कालस्य वा संख्यायाः अन्वयः भवति न वा, तत्र अन्वयकरणेन का ख्याति, अस्मिन् विषये भवन्तः सम्यक् अत्र आलोचितवन्तः। अपि च शाब्दबोधः कथं भवति अस्माकं प्राचीन परंपरायां वा अस्माकं शब्दशास्त्रे, यथा चैत्रः ओदनं पचति इति उदाहरणम् अत्र उपस्थापितवन्तः। चैत्रकर्तृक ओदन कर्मक विक्लिति अनुकूल व्यापारः, यथा व्यापार मुख्य विषयक शब्दबोधः वैयाकरणः स्वीकुर्वन्ति, तद् भवन्तः उपस्थापितवन्तः। यथा पुनश्च तत्र नैयायिकाः तत्र प्रथमान्तार्थ मुख्य विषयक शब्दबोधः कथं स्वीकुर्वन्ति, अस्मिन् विषये भवन्तः सम्यक् उक्तवन्तः। पुनश्च मल्टीडिसिप्लिनरी विषये भवन्तः सम्यक् उपस्थापितवन्तः। उदाहरणत्वेन प्रमाणं, तत्र शास्त्रेषु समेषां मतानि संकलनं भवति। यथा तत्र नैयायिकाः प्रमाणं भिन्नं स्वीकुर्वन्ति, मीमांसकाः वैयाकरणाः तत्र विभिन्नैः दार्शनिकैः तत्र प्रमाणानि भिन्नानि स्वीकृतानि। अस्मिन् विषये तत्र यथा लक्षणा अभिधा व्यञ्जना विषये प्रायतः सर्वेषु शास्त्रेषु आलोचना भवति इति भवन्तः उपस्थापितवन्तः। तत्र बहुविषयक गवेषणार्थं शब्दशक्ति इति उदाहरणम् अत्र भवन्तः उपस्थापितवन्तः। यथा अस्माकं शाब्दबोध मीमांसा वा शाब्दबोध विमर्शः इति अस्माकं NSR ताताचार्य महोदयानां तत्र त्रयो ग्रन्थाः 3 वॉल्यूम्स आर देयर इति भवन्तः उपस्थापितवन्तः। तत्र पदस्य किं स्वरूपं, तत्र विभिन्नैः शास्त्रकारैः यत् मतं प्रतिपादितं तत् सर्वम् अत्र प्रतिपादितम् अस्ति। तत्र किं नाम वाक्यं, पदसमूह वाक्यम् अर्थसमाप्तौ, पुनश्च एकतिङ्ग वाक्यं, तत्र प्रकृतिका प्रत्ययकः, अस्मिन् विषये भवन्तः सम्यक् उपस्थापितवन्तः। पुनश्च तत्र पदसमूह वाक्यं यदि वयं स्वीकुर्मः तर्हि परस्परेषु पदेषु तेषां कः सम्बन्धः, कथं तेषाम् अन्वयः भवति, अस्मिन् विषये भवन्तः सम्यक् उपस्थापितवन्तः। पुनश्च
आधुनिक धारायाम् अत्र महती संभावना वर्तते इति भवन्तः अत्र उपस्थापितवन्तः। अत्र पाणिनि व्याकरणस्य महात्म्यं, तत्र व्याकरणदृष्ट्या भाषाविज्ञानस्य कथं तुलनात्मकम् अध्ययनं भविष्यति, पुनश्च कम्प्यूटेशनल लिंग्विस्टिक वा तत्र संगणकीय भाषाविज्ञानं कथम् अत्र भविष्यति, तत्र ध्वनिविज्ञानं, तत्र फोनोलॉजी, पदविज्ञानं, मॉर्फोलॉजी, वाक्यविज्ञानं, सिंटैक्स, अर्थविज्ञानं, सिमेंटिक्स अस्मिन् विषये भवन्तः सम्यक् उक्तवन्तः। तत्र व्याकरणेन सह ध्वनिविज्ञानस्य, पदविज्ञानस्य, वाक्यविज्ञानस्य, अर्थविज्ञानस्य कः सम्बन्धः, अस्मिन् विषये अपि गवेषणा बहु विषयक गवेषणा प्रसंगे अत्र अपि छात्राः गवेषणं कर्तुं प्रभवेयुः। पुनश्च तत्र एतत् सर्वं, तत्र ध्वनिविज्ञानं भवतु, पदविज्ञानं भवतु, वाक्यविज्ञानं भवतु, अर्थविज्ञानं वा भवतु, अस्माकं जे सर्वे आचार्याः यथा सूत्रकर्ता पाणिनि, भाष्यकर्ता तत्र कात्यायनः, तत्र वार्तिककर्ता कात्यायनः, भाष्यकर्ता पतञ्जलिः, एते अस्माकम् आचार्याः सर्वे तत्र सांकेतिकरूपेण अत्र तैः सर्वं प्रतिपादितम् अस्ति। पुनश्च जे तावत् पाश्चात्य विद्वांसः जेषां माने जे वस्तुतः जानन्ति, जे आग्रहिणः सन्ति, तत्र यथा उदाहरणं भवन्तः उक्तवन्तः जॉर्ज कैडोना, तत्र अमेरिकातः आगत्य काश्यां रामप्रसाद त्रिपाठी सकाशात् कथं व्याकरणम् अधीतवान्, पुनश्च नोआम चोम्स्की तत्र पाणिनीय व्याकरणम् अधीत्य आधुनिक भाषा विज्ञाने कथं तस्य समन्वयः भवति, कथं तस्य प्रसंग आगच्छति, अस्मिन् विषये अपि भवन्तः उक्तवन्तः। पुनश्च तत्र यथा भवन्तः उक्तवन्तः, तत्र कर्तुः ईप्सिततमं कर्म, अत्र किं तावत् विज्ञानम् अस्ति, कम्प्यूटेशनल लिंग्विस्टिक माध्यमेन अस्य सूत्रस्य व्याख्यानं कथं भविष्यति, यदि अस्मिन् विषये अस्माकं शोधछात्राः, अस्माकं शोधनिर्देशकाः ये भवन्ति, ते यदि मार्गप्रदर्शनं करिष्यन्ति तर्हि नूतना गवेषणा अस्माकं कृते आगमिष्यति इत्यत्र नास्ति सन्देहस्य लेशः। एतत् सर्वं भवन्तः सम्यक् रूपेण अत्र उपस्थापितवन्तः। मन्ये अस्माकं ये शोधछात्राः, मार्गनिर्देशकाः सन्ति, तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः व्यासश्रीपरिवारपक्षतः भवतां कृते पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माभिः बहवः विद्वांसः अस्माभिः सह अद्य संयोजिताः सन्ति, यतोहि तत्र प्रियव्रत मिश्र महोदयाः अत्र विषयम् उपस्थापयिष्यन्ति इति हेतु अत्र बहवः विद्वांसः अत्र संयोजिताः सन्ति। तेषु अस्माकं ये वरिष्ठाः भवन्ति ते भवन्ति अत्र अस्माकं पण्डिचेरी केन्द्रीय विश्वविद्यालयात् चक्रधर बेहरा महोदयाः अस्माभिः सह संयोजिताः सन्ति। तत्र नारायण नम्बोदरी महोदयाः केरलतः, ओंकार पाठक महोदयाः अत्र संयोजिताः सन्ति। अस्माकं हरेकृष्ण पट्टजोशी महोदया अपि अस्माभिः सह संयोजिताः आसन्, इदानीं न दृश्यन्ते। पुनश्च GS चौधरी महोदया पाटलिपुत्रतः, गतिकृष्ण पाणिग्राही महोदयाः तत्र झारखण्डतः, गगनचन्द्र देव महोदया सबं सजनीकान्त महाविद्यालयात् संयोजिताः सन्ति। पुनश्च भगवान सामन्तराय, आदित्य नारायण दास, अस्माकं सुनेली देई महोदयाः सम्बलपुर विश्वविद्यालयतः, अस्माकं शोधछात्र चन्दन महान्ति, अस्माकं शोधछात्र विश्वनाथ महातो, एवं च बहवः अतनु बंदोपाध्याय महोदया अत्र अस्माभिः सह संयोजिताः सन्ति। एतदतिरिक्तम् अस्य कार्यक्रमस्य ये भवन्ति निर्देशकाः उमाकान्त पण्डा महोदयाः अपि अस्माभिः सह संयोजिताः सन्ति। न केवलम् अस्माकं भारत वर्षात् अपि तु भारतात् बहिरपि अस्माभिः सह अत्र संयोजिताः सन्ति विद्वांसः। इति हेतोः व्यासश्री परिवारपक्षतः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं साधुवादं कृतज्ञतां विनिवेद्य आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति सूचनां दातुम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् आचार्यान् बुद्धेश्वर षडङ्गी महोदयान्। आचार्यः भाइना म्यूट अच्छी भाइना। बहुकालः अस्माभिः व्यतीतः वैयाकरणानां मुखारविन्दात् पातञ्जलं जलं पातुं
किन्तु पश्यन्तु, हम तु प्रियव्रत महोदय सह न तु सममति विशिष्टः भव। किमर्थम् इति कृते बहुशास्त्रीय गवेषणं पश्यन्तु। यदा मया तु अत्र मणिपुरं प्रति आगतः, अत्र तु जलम् इत्यस्य व्यवहारं ते हिसिं कुर्वन्ति। तत्र जलं किमर्थमेव पानीयस्य अपरं नाम जलं भवति। अस्माकं संस्कृते जलम्, उत्कले पानी, तेन तु पानीयं पानी इत्यनयोः कश्चन सम्बन्धः अस्ति, किन्तु अत्र जनाः हिसिं शब्दस्य प्रयोगं कुर्वन्ति। तर्हि भाषाविज्ञानदृष्ट्या तत्र तावत् किं कारणं? तथैव याः भाषाः सन्ति, एकम् पदम् आनीय तत्र किमर्थं ते तादृशस्य वर्णस्य व्यवहारः कृतः। यतोहि एकोऽपि वर्णः अस्माकं यावत् ज्ञानं वर्तते, कदाचित् पदस्य प्रयोगः भवति नाम तस्य पदस्य कश्चन अर्थः वर्तते, तमर्थमुररिकृत्य तत्र व्यवहारः क्रियते। शिव शब्दस्य प्रयोगं पश्यन्तु, विष्णु शब्दस्य प्रयोगं पश्यन्तु, सरस्वती शब्दस्य प्रयोगं पश्यन्तु। तर्हि एषु स्थलेषु एव गवेषणमपि करणीयम्। अस्माकं या शास्त्रीय परंपरा अस्ति, विशेषतः टीका संपत्तिं पश्यन्तु, तत्र बहु विषयक गवेषणायाः एव परिसरः इतः पूर्वमेव समाम्नातः। किन्तु इदानीं जनाः किम् इच्छन्ति न, पश्यन्तु संस्कृतं किमर्थं पठिष्यामः, यदि सर्वाणि कार्याणि साधितानि अन्यत् किमपि नास्ति तर्हि सा एव भाषा मृता इति। अतएव मम तु लक्ष्यं तथैव भवति, अहमपि तथैव चिन्तयामि। अनेनैव प्रकारेण गवेषणं भवति। जलम् एकमेव पदम् उररीकृत्य व्याकरणस्य प्रभावः, तत्रत्य व्याकरणः किं वदन्ति, अस्माकं व्याकरणः किं वदन्ति, तत् सर्वं सन्तुल्य एव पुनश्च पाणिनीयतन्त्रस्य प्रयोगः एव महान् प्रयोगः इति यदि वयं तावत् कर्तुं प्रभवामः, तेन बहुविषयक शास्त्र गवेषणा परम्परा एव महती स्यात्। अस्माकं संस्कृतमाता सर्वत्रैव स्वकीयां कीर्तिं व्यापारयिष्यति, नास्त्यत्र सन्देहस्य अवसरः। एतदर्थम् अस्माकं कादम्बरी मध्ये वर्तते, कलह भवतु स एव कलह शास्त्रकलह भवतु, विच्छेदः भवतु स एव विच्छेदः शृङ्गारविच्छेदः भवतु, तेन तु आनन्दः अस्ति। अस्तु, तथापि बहूनां विषयाणां स्वयमेव प्रियव्रतमिश्रः एव गवेषणायाः विषयः। एकः एव छात्रः केन उपायेन अध्ययनं कृत्वा सामान्य महाविद्यालय आदर्श महाविद्यालय, आदर्श महाविद्यालय जगन्नाथ विश्वविद्यालय, जगन्नाथ विश्वविद्यालय काशी हिंदी विश्वविद्यालय जावत् एव गतः। अतएव का परंपरा तत्र वर्तते, कीदृशं वैचक्षण्यम् अपेक्षते, कानि कारणानि वर्तन्ते, अतः सेव गवेषणायाः विषयः इदानीं छात्राणाम्। अतएव तदेव अहं वदामि, अनेनैव प्रकारेण अस्माकं गवेषणमपि भवेत्। अस्तु, तर्हि आगामिनि भानुवासरे पुनश्च वयं पश्यामः। श्रीमन्त अस्माकं चक्रधर बेहरा महोदयः किमपि प्रश्नम् इच्छन्ति। पृच्छन्तु, चिन्ता नास्ति। बेहरा सार् वदन्तु। लेफ्ट इति वदन्तु। न रेज को माने हाथ उठेछन्ति। अस्तु, चक्रधर तथा नास्ति। प्रथमवारमेव प्रियव्रत भ्रातरम् एक प्रथमवारमेव अहं दृष्टवान्। यथा तैः भाषणं कृतं सविनयेन विषय उपस्थापनार्थं, तदर्थं तेभ्यः धन्यवादमेव दातुं मया हस्तः उपरि कृतः, अन्यथा किमपि नास्ति। मया बहु शोभते, बहु रोचते अपि भाषणम्। अतः तेभ्यः हार्दाः तत्र प्रियव्रतवर्याः सम्मानभाजः, तेषां कृते धन्यवादं प्रदर्शयामि। धन्यवादः। अस्तु, इयमेव गुरुकुल परंपरा, विनम्रता, गंभीरता, ज्ञान गंभीरता च अस्माकं लक्ष्मी भवति। एतदर्थम् एव प्रियव्रतस्य सविधे एतादृशी लक्ष्मी दृश्यते। स्वयमेव रामानुज देवनाथन महोदय एतेषां गुरवः, स एव साक्षात् समुद्रतुल्यः। अस्तु, प्रियव्रताय पुनः पुनः एव धन्यवादं व्याहरामः, शुभाशंसं च ज्ञापयामः। आगामिनि भानुवासरे अस्माकं लक्ष्यमस्ति तत्र शारदा लिपिमुररीकृत्य व्याख्यानत्रयं वयं तावत् करिष्यामः।
अतः तदर्थमेव प्रयासः क्रियते। तदनन्तरं पुनश्च बहुविषय गवेषणां मुररीकृत्य बहूनि व्याख्यानानि भविष्यति, सर्वेषु शास्त्रेषु भविष्यति। अलङ्कारशास्त्रं मुररीकृत्य, दर्शनशास्त्रं मुररीकृत्य, मीमांसाशास्त्रं मुररीकृत्य एव भविष्यति। अस्तु, इदानीं शान्तिपाठस्य कालः। अद्य तु वस्तुतः एकः एव श्रोता, अद्य तु बहुविषय व्यापारवान्। किमर्थम् इत्युक्ते सर्वत्रैव पश्यन्तु, सर्वे एव वरिष्ठाः सन्ति। राहुल पोखरियाल महोदयः सन्ति, भगवान् सामन्तराय महोदयः सन्ति, हरे कृष्ण पटजोशी महोदयः सन्ति, स्वयं प्रशान्त महला महोदयः, चक्रधर बेहरा महोदयः। अहं तु पश्यामि इयं सभा सामान्य सभा न भवति। अस्तु, एतत्तु अस्माकं कर्मणः फलम्। अस्तु, पण्डा महोदयः सम्प्रार्थन्ते, शान्तिमन्त्रम् उपस्थापयन्तु। ओम परमात्मने नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांतिः, अंतरिक्षं शांतिः, पृथिवी शांतिः, रापः शांतिः, ओषधय शांतिः, वनस्पतय शांतिः, विश्वे देवा शांतिः, ब्रह्म शांतिः, सर्वं शांतिः, शांतिरेव शांति, सामा शांतिरेधि। ओम शांतिः शांतिः शांतिः। ओम सर्वेभ्यो नमो नमः। अस्तु, सर्वे अनम्यूट कुर्वन्तु, विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे सर्वे भवन्तु सुखिनः, सर्वे निरामयामः, सर्वे जयतु भारतम्, जयतु भारतम्, जयतु संस्कृतम्, जयतु व्याख्यानम्, जयतु अनुसन्धानम्।